परम्परायै नमो नमः। यः कान्तो अनन्तो वरगुणगणैकास्पदमको माताशेषामध्यः परमकपदो वाङ्मनसयोः अपोमिर्योन्नतजनदृशामादिपुरुषो मनस्तत्पादाब्दे परिचरणधत्तं भवतु मे प्रणम्य शिरसा जास्तदानिष्ठेन प्रकाश श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजापादरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रीमते वेदान्तदीपे तृतीये अविरोधाध्याये साधनाध्याये प्रथमः स्मृतिपादः वा प्रथमः प्राणपादः इल्ल वैराग्यपादः तदत्र अधिकरणं दशमम् अधिकरणं वा तृतीयम् अधिकरणम् अनिष्टादिकारी अधिकरणम् अनिष्टादिकारिणामपि च श्रुतेः अथवा श्रुतं संयमनेत्वनुभूय इतरेषाम् आरोहावरोहौ तद्गतिदर्शनात् स्मरन्ति च अपि सप्त तत्रापि तद्व्यापारादविरोधः विद्याकर्मणोरिति तु प्रकृतत्वात् न तृतीये तथोपलब्धेः स्मर्यतेऽपि च लोके दर्शनाच्च तृतीयशब्दावरोधः संशोकजस्य इति दशसूत्रात्मकम् इदम् अनिष्टादिकारी अधिकरणम्। तत्र चन्द्रारोहावरोहौ विनैव गतागति केवलपापकारिणां पुण्यकर्माणः ऊर्ध्वलोकं गच्छन्ति अग्रे सरन्ति तत्रत्यं सुखादिकम् अनुभवन्ति क्षीणे पुण्ये मर्त्यलोकं विशन्ति। यदि एते पापकारिणः एव आत्मानः केचन तेषां तु पुण्यलोके पुण्यकर्मानुगुणसुखानुभवस्य अवसरः एव न भवति। अतः ते चन्द्रमसम् अधिरोहन्ति इत्यादिरूपेण गतिः एव नापेक्षिता खलु। अतः चन्द्रादि आरोहणं विनैव एतेषां गतागति गमनागमनादिकम् इत्यर्थः। कदा कृतम् अतीतं भवति चेत् कृतात्यये यत् कृतं तत् अतीतं भवति। अतः एतत् मनुष्यदेहं परित्यज्य यदा गच्छन्ति तदानीं पुण्यकर्मणः एव अभावात् तत्कृत पुण्यलोक अनुभवः स्वर्गादि अनुभवः अपि नास्ति।
अतः चन्द्रादि आरोह अवरोहादिकं विनैव धूम्रादिमार्गेण एते बहिरायान्ति। नाम पुनः मानवमावर्तम् आवर्तन्ते इत्याद्युक्तरीत्या समागच्छन्ति। पापकर्माणः अतः कपूयां योनिं प्राप्नुवन्ति। अतः स्पष्टयति। विहित तदादौ अस्य अधिकरणस्य पारायणं विहिताकरणप्रतिषिद्धसेवारताः पापकर्माणः अपि धूमादिना चन्द्रमसं गत्वा निवर्तन्ते उत न इति संशयः। पापकर्माणः धूमादिना चन्द्रमसं गत्वा निवर्तन्ते उत न इति प्रश्नः, इति संशयः। गत्वैव निवर्तन्ते इति पूर्वः पक्षः। ये वैके चास्माल्लोकात् प्रयन्ति चन्द्रमसमेव ते सर्वे गच्छन्ति इति सर्वेषाम् अविशेषेण चन्द्रगमनश्रुतेः प्राब्धान्तस्तु अथ इमे ग्रामे इष्टापूर्तें तत्तमित्युपासते ते धूममभिसम्भवन्ति इति धूमादिना चन्द्रगमनस्य पुण्यकर्मफलत्वश्रवणात् तद्रहिताः पापकर्मणो न गच्छन्तीति। ये वैके च इति वचनं सर्वेषां पुण्यकर्मणां चन्द्रगमनविषयम्। सूत्रार्थस्तु अनिष्टाधिकारिणामपि च श्रुतम्। अनिष्टाधिकारिणाम् इष्टापूर्ताद्यकुर्वतां पापिनामपि चन्द्रगमनमस्ति। ये वैके च इति यतो अविशेषेण श्रुतम्। संयमने त्वनुभूयते इतरेषाम् आरोहावरोहौ तद्गतिदर्शनात्। यांस्तु विशेषः संयमने यमशासने पापफलमनुभूय इतरेषां पापिनां चन्द्रारोहावरोहौ कुतः तद्गतिदर्शनात्। पापिनां यमसदनगतिदर्शनात्। वैवस्वतं सङ्गमनं जनानाम् इत्यादौ स्मरन्ति च। सर्वे चैते वशं यान्ति यमस्य भगवन् किल इति पराशरादयः स्मरन्ति च। सप्तापि रौरवादयो लोकाः अपि सप्त पापिनां गन्तव्यत्वेन स्मर्यन्ते। ननु सप्तसु लोकेषु गच्छतां कथं यमसदनप्राप्तिः इत्यत्राह। तत्रापि तद्व्यापारादविरोधः। सप्तस्वपि रौरवादिलोकेषु तद्व्यापारादेव गमनात् यमवश्यतायाः अविरोधः। अतः पापिनामपि यमयातनाश्च अनुभूय चन्द्रारोहावरोहौ अवर्जनीयौ इति प्राप्ते उच्यते। विद्याकर्मणोः इति तु प्रकृतत्वात् तु शब्दः पक्षव्यावृत्त्यर्थः। न च पापकर्मणाम् अर्चिरादिना ब्रह्मगमनं धूमादिना चन्द्रगमनं च सम्भवति। तयोः विद्याकर्मणोः फलत्वात् कथमवगम्यते तत्फलत्वम् इति तु प्रकृतत्वात्। इत्थं प्रकृतत्वात्
विद्याकर्मणि हि प्रकृत्य तत्फलत्वेन गतिद्वयं प्रतिपाद्यते तद्यैत्थं विदुर्ये मे अरण्ये श्रद्धा तप इत्युपासते तेऽर्च्युषमभिसम्भवन्ति अथ य इमे ग्राम इष्टापूर्ते दत्तमित्युपास्ते उपासते ते धूममभिसम्भवन्ति इति च पापिनां विद्यारहितत्वेन ब्रह्मगमनाभावात् पुण्यकर्मरहितत्वेन चन्द्रगमनमपि न सम्भवति इत्यर्थः पञ्चम्यावाहुता वापः पुरुषवचसो भवन्ति इति पञ्चमाहुत्या देहारम्भश्रवणात् तस्याः चन्द्रगमनपूर्वकत्वेन पापिनामपि देहारम्भाय चन्द्रगमनम् अवश्यं भवति इत्याशङ्क्याः न तृतीयतथोपलब्धेः केवलपापकर्माणः तृतीयस्थानं न तृतीये स्थाने देहारम्भाय पञ्चमाहुत्यपेक्षास्ति तथोपलब्धेः वेत्थ यथा केनासौ लोको न सम्पूर्यते इति द्युलोकस्य अप्राप्ता कः इति प्रश्नस्य प्रतिवचने अथैतयोः पथोः न कतरेण च तानीमानि क्षुद्राण्यसकृतावर्तीनि भूतानि भवन्ति जायस्वं म्रियस्वेत्येतत् तृतीयं स्थानं तेनासौ लोको न सम्पूर्यते इति तृतीयस्थानस्य द्युलोकाप्राप्तिश्रवणात् तस्य देहारम्भे पञ्चमाहुत्यनपेक्षत्वं हि उपलभ्यते स्मर्यतेऽपि च लोके पुण्यकर्मणामपि केषाञ्चित् द्रौपद्यादीनां देहारम्भे पञ्चमाहुत्यनपेक्षत्वं शिष्टलोकेऽपि च स्मर्यते श्रुतावपि दृश्यते केषाञ्चित् देहारम्भे पञ्चमाहुत्यनपेक्षत्वं तेषां खल्वेषां भूतानां त्रीण्येव बीजानि भवन्त्यण्डजं जीवजमुद्भिजम् उद्भिजं च इति स्वेदजोद्भिजयोः देहारम्भे पञ्चमाहुत्यनपेक्षत्वम् आण्डजं जीवनमुद्भिज्यम् इत्यत्र स्वेदजस्य ग्रहणं न दृश्यते इत्याशङ्क्याः आण्डजं जीवजमुद्भिज्यम् तृतीयशब्दावरोधः संशोकजस्य आण्डजं जीवजमुद्भिज्यम् इत्यत्र तृतीयेन उद्भिज्यशब्देन संशोकजस्य स्वेदजस्य अवरोधः संग्रहः इत्यर्थः अतः केवलपापकर्मणां चन्द्रारोहावरोहौ च न सम्भवतः इति अनिष्टाधिकार्यधिकरणम् अनिष्टाधिकारिणाम् अपि च श्रुतम् अनिष्टाधिकारिणां कृते अपि चन्द्र आरोह अवरोहौ वर्तते इति पूर्वः पक्षः। अनिष्टाधिकारिणः करोति कुर्वन्ति इति कारिणः अनिष्टमेव कुर्वन्ति तत्तादृशाः अनिष्टाधिकारिणः पापकर्माणः तेषां कृतेपि चन्द्र आरोह अवरोहः वर्तते।
यतोहि येषोऽपि पंचम आहुतौ आहुतिः भवति चेदेव खलु जीवरूपेण शरीरादिकम् अवाप्य अस्मिन् मानवलोके स्वीयं पूर्वकृतं कर्मादिकम् अनुभोक्तुम् आगन्तुम् अर्हति। ये इष्टाधिकारिणः ते तु स्वर्गलोकादिकं गच्छन्ति, तत्र कृतं पुण्यं यदस्ति तदाधारेण अनुभवादिकम् अवाप्य क्षीणे पुण्ये समायान्ति। ते तु इष्टाधिकारिणः, इष्टं कुर्वन्ति। यत् इष्टं कर्मादिकं नित्यनैमित्तिकप्रायश्चित्तं काम्यं निखिलमपि कुर्वन्ति, कृत्वा तदवाप्य आयान्ति। अतः आरोहः अवरोहः पुण्यकर्मणां विषये तु योग्यं। पापकर्मणः किमर्थं तत्र गच्छन्ति, अतः न गच्छन्ति इति सिद्धान्तिनाम् अभिप्रायः। परन्तु अवरोहः पंचमाहु आहुतौ भवेत् चेत् धूमादिमार्गेण एषः गच्छति चेदेव खलु वर्षो भूत्वा प्रवर्षति इत्यादिरूपेण आगत्य पुरुषं प्रविश्य अन्ततो गत्वा योषित्प्रवेशं करोति। अतः पंचमाहुतिरेव न भवति तदानीं यदि एषः न गच्छति। अतः एतस्यापि गमनं भवेदेव। श्रुतिरपि अनिष्टाधिकारिणामपि गमनं वक्ति एव। अतः गत्वैव निवर्तन्ते के पापकर्माणः। कीदृशाः ते पापकर्माणः इति चेत् के इति चेत् विहितं ये न कुर्वन्ति, अविहितं ये कुर्वन्ति ते एव पापकर्माणः। आश्रमानुगुणं वर्णानुगुणं दायित्वानुगुणं यद्यत् विहितं तत् न करोति तर्हि सः पापी। यत् अविहितं करोति, अन्याश्रमस्थं कर्म करोति, अन्यवर्णस्थं च कर्म करोति, तत् निषिद्धं खलु, निषिद्धस्य आचरणं करोति, अतः पापी। एते पापकर्माणः अपि गत्वैव निवर्तन्ते। चन्द्रमसादिलोकं गत्वा एव आगच्छन्ति, तदानीमेव पंचमावाहुतौ पुरुषवचसो भवन्ति इत्याकारकं तु योग्यरूपेण अन्वितं भवति। श्रुतिरपि ये वै के च अस्माल् लोकात् प्रयन्ति, अस्मात् लोकात् ये वै के च प्रयन्ति इति वर्तते वदति। ये वै के च इति चेत् ये केचन गच्छन्ति इत्यर्थः। ये केचन इति चेत् यथा पुण्यकर्माणः तथा पापिनः अपि भवन्ति, गच्छन्ति एव। ते चन्द्रमसमेव गच्छन्ति, एवकारोऽपि अस्ति तत्र पुनः। तावदेव न, चन्द्रमसमेव ते सर्वे गच्छन्ति इति सर्वेषां कृते एव गमनं प्रोक्तम्। अतः अविशेषेण शेषः एव न भवति, सर्वेषामेव गमनम्, अतः अविशेषेण गमनम्। एवञ्च तत्र चन्द्रगमने कोऽपि तत्र विशेषनियमः एव नास्ति। पुण्यकर्माणः एव गच्छन्ति इत्यत्र तु नोक्तं, ये वै केचन इति अवदत्। अतः सर्वेषामेव गमनं, पापिनामपि गमनं, चन्द्रगमनं गच्छन्ति चेत् आगच्छन्त्येव, यतोहि पापिनः जानीमः एव। अतः चन्द्र आरोह अवरोहौ पापकर्मणाम् अपि पापिनां कृतेपि समानमेव भवत्येव
इति प्रबले पूर्वपक्षे प्राप्ते अनिष्टाधिकारिणामपि गमनागमनं श्रुतं चन्द्रारोहावरोहौ श्रुतम् इति प्रबले पूर्वपक्षे प्राप्ते श्रुतिप्रमाणानुगुणं वदति। अतः प्रबलपूर्वपक्षः। तदानीं वक्ति राद्धां तस्तु अथय इमे ग्रामे इष्टापूर्ते दत्तमित्युपासते ते धूममभिसंभवन्ति। स्पष्टं वाक्यं। ये पुण्यकर्माणः ते धूमम् अभिसंभवन्ति। धूमात् चन्द्रमसलोकं गच्छन्ति, तत्र इन्द्रादिलोकं प्राप्नुवन्ति, क्षीणे पुण्ये प्रत्यवरोहन्ति। नाम ये केचन ग्रामे इष्टं पूर्तं कुर्वन्ति, इष्टं यागादि पूर्तं खातादि, जनसहायकार्यरूपेण कूप तटाकादीनां निर्माणरूपं कर्म कुर्वन्ति, अन्नदानादिकं कुर्वन्ति, दत्तं दानम्। एवं यज्ञयागादिकम् आचरन्ते। इष्टं पूतञ्च कुर्वन्तः, दत्तम् इत्येवं रूपेण अन्यस्मै दानादिकं ब्राह्मणस्य कृते एवं दरिद्राणां कृते च अन्येषां कृतेपि यद्यद् यस्य कृते यद्यदपेक्षितं तत्तादृशं सर्वमपि यच्छति। गुरुकुलादिनिर्माणं कृत्वा विद्यादानादिकमपि करोति। ते सः पुण्यकर्मा। तत्तादृशाः पुण्यकर्माणः ते पुण्यकर्माणः धूमादिना चन्द्रमसलोकं गच्छन्ति। कुतः? पुण्यं कर्म कृतवन्तः अतः। पुण्यकर्म कृतं अतः पुण्यस्य फलम् इति चेत् इन्द्रादिलोकानुभवः। अतः ते गच्छन्ति। तद्रहिताः चेत् ग्रामे इष्टापूर्तादिकं दत्तं दानादिकं ये न कुर्वन्ति तद्रहिताः भवन्ति ते। तद्रहिताः के चेत् पापकर्माणः। तद्रहिताः पापकर्माणः ते गच्छन्ति इति चेत् एते न गच्छन्ति इत्येव अर्थः। ते न गच्छन्ति इति स्पष्टं ज्ञायते खलु। तर्हि सर्वेषां ये केचन इति उक्तं खलु। पुण्यकर्म ये केचन वर्तन्ते ते सर्वेपि इमं लोकं परित्यज्य चन्द्रमसमेव सर्वे गच्छन्ति इत्युक्तं खलु इति चेत् ते सर्वे इति चेत् ये केचन पुण्यकर्माणः वर्तन्ते ते सर्वे इत्यर्थः। सर्वे इत्यस्य पुण्यकर्माणः पापकर्माणः सर्वे इति नार्थः। ये केचन पुण्यकर्माणः वर्तन्ते ते सर्वेपि गच्छन्ति। नाम पुण्यकर्म कृतं चेत् तैः तत्तादृशं लोकं चन्द्रमसादिकम् इन्द्रलोकादिकं स्वस्वपुण्यकर्मानुगुणत्वेन रूपेण अनुभवार्थं गन्तव्यमेव। यतोहि पुण्यस्य पापस्य च अनुभवेनैव नाशः। अनुभवः भवेदेव खलु। अतः ते सर्वे गच्छन्ति इत्यर्थः। पुण्यकर्माणः पापकर्माणः अपि सर्वे इति नार्थः। अतः स्पष्टयति ये वै के च इति वचनं सर्वेषां पुण्यकर्मणां चन्द्रगमनविषयं। सर्वेषाम् इत्यस्य जनसामान्यानां सर्वेषां जनिं प्राप्तानां पापिनामपि इति नार्थः। अतः सूत्रम् इदं यद्वर्तते तत् पूर्वपक्षसूत्रम्। अतः तत् स्पष्टयति सूत्रार्थस्तु अनिष्टाधिकारिणामपि च श्रुतं
अनिष्टाधिकारिणामपि इष्टापूर्ताद्यकुर्वतामपि इष्टं न कुर्वन्ति अनिष्टाधिकारिणः अनिष्टं कुर्वन्ति अविहितं कुर्वन्ति अकुर्वतां पापिनामपि चन्द्रगमनमस्ति ये वै केच इति अविशेषेण श्रुतौ उक्तत्वात् अविशेषेण श्रुतं श्रुतौ अतः श्रुतत्वात् सर्वेषाम् एव वर्तते इत्येवं रूपेण इदं पूर्वपक्षसूत्रं तत्कृते इदम् उत्तरं वर्तते नाम ये वै केचन इत्याकारकं तु अविशेषेण पुण्यकर्मणां विषये एव वदति केचन पुण्यम् अधिकादधिकं कुर्वन्ति केचन सामान्यरूपेण मध्यमरूपेण कुर्वन्ति केचन किञ्चिदेव पुण्यकर्मादिकं कुर्वन्ति परन्तु ये केचन पुण्यकर्म कृतवन्तः ते सर्वे गच्छन्ति मध्यमः अपि गच्छति अल्पपुण्यकर्मा अपि गच्छति अल्पपुण्यकर्मा अल्पसमयं स्थित्वा आयाति अधिकादधिकपुण्यकर्मा अधिकादधिकं तत्र इन्द्रादिलोकसुखादिकम् अनुभूय प्रत्यायाति अतः ते सर्वे गच्छन्ति इत्यर्थः पुण्यकर्माणः इयांस्तु विशेषः ते गच्छन्ति परन्तु पुण्यकर्मभिः पापादिकमपि आचरितं चेत् तत् पापकर्मणः फलमपि अनुभूय गच्छन्ति इदमिदानीं पुण्यकर्मादिकम् आचरितम् अस्माभिः आलोकितं पूर्वं तु सः राक्षससदृशः एव आसीत् पापी एव आसीत् तर्हि कृतं पुण्यकर्मादिकम् अतः पापकर्मादिकं नष्टं वा इति चेत् नष्टं न भवति यत् कृतं पापं तस्यापि फलम् अनुभूयैव पुण्यकर्मणः फलार्थं गच्छति अतः इयांस्तु विशेषः संयमने तु अनुभूय यमस्य यातनादिकं यद्वर्तते सम्यक् नियमनादिकं यद्वर्तते शिक्षादिकं यद्वर्तते तत्सर्वम् अनुभूयैव तत्र गच्छति इत्यर्थः संयमने यमशासने पापफलमनुभूय अयं संयमने एव अनुभूय एव यदि पापिनः पापकर्माणः अतः पापफलस्य फलम् अनुभूयैव तेषां कृतेपि चन्द्रारोहावरोहौ पापकर्मणः फलं किं यमशासनं यमस्य लोकः रौरवादिनरकं यमशासनेन तदनुभूय गच्छन्ति पुनः आयान्ति पुण्यकर्मणः शेषादिकं वर्तते चेत् साक्षात् गच्छन्ति नास्ति चेत् तत्र आगत्य पुनः अनुसन्धाय कृत्वा अनन्तरं गच्छन्ति गन्तुमपि अवकाशः वर्तते यदि पापमेव वर्तते तर्हि तल्लोकमेव न गच्छन्ति पञ्चम आहुति प्रसक्तिः एव न भवति अत्रैव भूतप्रेतादिरूपेण वा अन्यान्यजीवरूपेण वा पाषाणादिरूपेण वा अचित्प्रायिकरूपेण वा क्षुल्लजीवकाजीवादिरूपेण वा अत्रैव जीवन्ति अतः स्पष्टयति पापफलमनुभूय इतरेषां पापिनां चन्द्रारोहावरोहौ कुतः तद्गतिदर्शनात् पापिनां कृते तद्गतिः पापिनां कृते गतिः यमसदनगतिः तस्य दर्शनात् यमसदनं विवस्वान् वैवस्वतं संगमनं जनानां सामान्यानां एतेषां जनानां
पापकर्मिणां वैवस्वतं संगमनं विवस्वतः योऽयं लोकः तल्लोक संगमनम् इत्यर्थः। स्मरन्ति च स्मृतिवचनमपि तदेव स्मारयति। सर्वे चैते वशं यान्ति यमस्य भगवन् किल इति पराशरादयः स्मरन्ति च। सर्वे च एते पापिनः कस्य वशं? यमस्य वशं यान्ति। इति पराशरादयः अपि व्यासादयः अपि स्मृतौ विष्णुपुराणादिषु अस्मत्कृते स्मारयन्ति स्पष्टरूपेण। अतः पुण्यकर्माणः एव चन्द्रारोहावरोहादिकं कुर्वन्ति, पापकर्माणः न। वैवस्वतम् इति वदन्ति, परन्तु यमसदनं सर्वेषां कृते नास्ति। रौरवादि नरकप्राप्तिः इत्येव खलु उच्यते इति चेत् सत्यं। रौरवादि नरकादिकम् इत्युच्यते। रौरवादि नरकमपि यमशासनाधीनमेव। अतः स्पष्टयति अपि सप्त सप्त अपि रौरवादि सप्त लोकाः अपि पापिनां गन्तव्यत्वेन रूपेण स्मर्यते। ननु सप्तसु लोकेषु गच्छतां कथं यमसदनप्राप्तिः? एतत् सप्तलोके गच्छन्ति चेत् यमसदनप्राप्तिः न भवति खलु इति चेत् सप्तलोकगमनं यमसदनगमनतुल्यमेव, तत्समानमेव, तदधीनमेव तत्। तत्रापि तद्व्यापारात्, नाम तेषु सप्तसु लोकेषु अपि तस्यैव व्यापारः, यमस्यैव व्यापारः, शिक्षादिव्यापारः, वेदनादिव्यापारः एव भवति। व्यापारादेव गमनात् यमवश्यतायाः तत्र अविरोधः। नाम कोऽर्थः? विवस्वत् लोकं प्राप्तुमपि योग्यो नास्ति तत्तादृशपापकर्म रौरवादिनरकादिकं प्राप्य, तत्र यातनादिकं प्राप्य, तदनन्तरं विवस्वद्लोकं प्राप्य, विवस्वद्लोके च पुनः तदीयवश्यतायां भूत्वा तद्वशेन पूर्णरूपेण एषः शिक्षितः, जागृतः, अन्ततो गत्वा पुनरपि चन्द्रारोहं कृत्वा पुनरागत्य अत्र जीवलोके पञ्चमाहुति अधिकारी भवति, पञ्चमाहुतेः अधिकारी भवति। अत एव वदन्ति जीवरूपेण मनुष्यरूपेण तत्रापि जन्मप्राप्तिः एव एकं सुकृतम् इत्येवं रूपेण भावनीयम्। एवमेव विभाव्यम्। यतोहि बहुजन्म सुकृतफलरूपेणैव वयम् एतादृशं जन्म प्राप्नुमः। तत्तादृशं जन्म प्राप्तं तदानीमपि वयं पापाधिकारिणः भवामः चेत् तदानीं रौरवाद्यपेक्षयापि अधोधो विद्यमानमेव नरकादिकं प्राप्नुमः। अतः कथमपि एतज्जन्मनि उत्तीर्णताभावः भवेत्, पुण्यकर्माद्यनुष्ठानपुरस्सरं भगवति शरणागत्यादिकं कृत्वा तदनुसन्धानपुरस्सरं तदुपासनादिना तन्निरन्तरस्मरणादिना तमेव अधिगन्तुं पूर्णरूपेण प्रयत्नः अनेन चेतनेन आस्थेयः, आस्थेय एव। अतः इदं जाग्रद्वचनम्, इदमधिकरणमेव तत्तादृशम् स्पष्टयति। अतः पापिनामपि यमयातनाश्च अनुभूय
यमयातनाश्च अनुभूय अनन्तरं चन्द्रारोहावरोहौ अवर्जनीयौ। यमयातनां प्राप्नुवन्ति, शिक्षिताः भवन्ति, अनन्तरं चन्द्रारोहावरोहादिकं तेषां कृते पापिनां कृतेपि भवत्येव खलु। अतः तेपि तत्तादृश चन्द्रमसलोकाधिकारिणः एव आरोहावरोहौ एतेषां कृते सम्भवत्येव इति किमर्थं न भवति इति तदापि पुनः पूर्वपक्षदृष्ट्या आक्षेपे प्राप्ते उच्यते। पश्यन्तु भोः, तत्र अर्चिरादिमार्गः एवं धूम्रादिमार्गः इत्येवं रूपेण प्रोक्तः। सः धूम्रादिमार्गः कर्माधिकारिणां कृते, अर्चिरादिमार्गः विद्याधिकारिणां कृते इत्येवं रूपेण स्पष्टयति। अयं पापी तु न हि विद्याधिकारी नापि च कर्माधिकारी, अतः एतस्य कृते एतादृशचन्द्रारोहावरोहः न सम्भवत्येव। यद्यपि यमशासनादिना रौरवादि नरकादिकञ्च अनुभूय शिक्षितः अपि अभवत्, तथापि एतस्य कृते इदानीं तु कथमपि चन्द्रारोहावरोहादिकं भवितुं नार्हति। कथमुच्यते? पश्यन्तु, विद्याकर्मणोरिति तु प्रकृतत्वात्। विद्याकर्मणोरिति तु शब्दः पक्षव्यावर्त्यर्थः। नाम एते पापिनः अपि यमयातनादिकम् अनुभूय अनन्तरं चन्द्रारोहणं कुर्वन्ति, तदवरोहणं च कुर्वन्ति, पञ्चमावाहुदाहौ पुरुषवचसः भवन्ति इति चन्द्रारोहावरोहः एतेषां कृतेपि वर्तते एव अन्ततो गत्वा इति यदुक्तं तस्य पक्षस्य निराकरणं करोति तु शब्देन। कुतः? विद्याकर्मणोः इत्युक्तत्वात्। न च पापकर्मणाम् अर्चिरादिना ब्रह्मगमनम्। एते तु पापकर्माणः, पापिनः, तेषां कृते तु ब्रह्मगमनं नास्ति, अर्चिरादिना ब्रह्मगमनं नास्ति। अर्चिरादिना ब्रह्मगमनं तेषामेव ये परं विद्याधिकारिणः, 32 विद्याधिकारिणः, उपासनाधिकारिणः, भगवद्ध्यानपराः, अनुसन्धानपराः, भगवति रताः उपासकाः, परमपुरुषं निरन्तरं तैलधारावदविच्छिन्नस्मृतिसन्ततिरूपेण अनुसन्धानं कुर्वन्तः, तस्मिन्नेव शरणागताः ये वर्तन्ते ते एव विद्याधिकारिणः, ब्रह्माधिकारिणः भवन्ति, ब्रह्मगमनं कुर्वन्ति। धूमादिना मार्गेण चन्द्रमसञ्च चन्द्रगमनञ्च भवति। चन्द्रगमनञ्च एतेषां कृते न भवति। केषां? पापकर्मणां कृते। कुतः? चन्द्रगमनं धूमादिमार्गेण एतेषां कृते भवति ये परम् इष्टापूर्तं दत्तमित्युपासते, कर्माधिकारिणः। अतः पुण्यकर्मणां कृते अर्चिरादिगमनमपि नास्ति, धूम्रादिमार्गेण चन्द्रगमनमपि न सम्भवति। तयोः नाम चन्द्रगमन ब्रह्मगमनयोः विद्याकर्मणोः फलत्वात्। विद्यायाः फलं ब्रह्मगमनम्, एवं कर्मणः फलं चन्द्रगमनं, नाम सुखलोकादिगमनम्, इन्द्रादिलोकगमनम् इत्यर्थः। कथमेतदवगम्यते? इति तु प्रकृतत्वात्। इति तु प्रकृतत्वात्, इत्थमेव खलु प्रकृतमिदं। नाम विद्याकर्मणि प्रकृत्यैव एतत् फलम् उभयमपि, किमिति ब्रह्मगमनं चन्द्रगमनम् इति एतदुभयमपि प्रवृत्तम्। विद्याकर्मणि हि प्रकृत्या
तत्फलत्वेन नाम विद्याकर्मणोः फलत्वेन गतिद्वयं प्रोक्तम् अर्चिरादिगतिः धूम्रादिगतिः अर्चिरादिगतिना ब्रह्म अवाप्नोति धूम्रादिगतिना इंद्रादिलोकमवाप्नोति कथमुच्यते प्रमाणं पश्यन्तु तद्य इत्थं विदुर्ये च मे अरण्ये श्रद्धा तप इत्युपासते ये अरण्ये इदम् इत्थम् इत्येवं रूपेण परमपुरुषं लोकञ्च सर्वं जानन्तः सम्पूर्णमिदं व्यावहारिकं निखिलञ्च लोकं परित्यज्य अरण्ये भवन्ति तपश्चर्यादिकं कुर्वन्ति श्रद्धा तप इत्युपासते श्रद्धया तपः कुर्वन्तः परमपुरुषस्य उपासनं कुर्वन्ति ते अर्चिषमभिसम्भवन्ति अर्चिः प्रकाशः प्रकाशं प्रकाशमार्गम् अभीतः परितः पूर्णरूपेण अर्चिर्मार्गरूपम् उपादाय गच्छन्ति परिगृह्य गच्छन्ति य इमे ग्राम इष्टापूर्ते दत्तमित्युपासते अन्ये ये केचन ग्रामे निवसन्तः इष्टापूर्तादिकं कुर्वन्तः दानादिकं कुर्वन्तः ये परम् उपासनं कर्मोपासनं कुर्वन्ति ते धूममभिसम्भवन्ति धूममार्गमेव गच्छन्ति पापिनां विद्यारहितत्वेन ब्रह्मगमनाभावात् पुण्यकर्मरहितत्वेन चन्द्रगमनमपि न सम्भवति पापिनः एतेषां तु विद्यासम्बन्धो नास्ति ज्ञानसम्बन्धो नास्ति ब्रह्मसम्बन्धो नास्ति परमपुरुष ज्ञानसम्बन्धो नास्ति भक्तिरूपापन्नज्ञानसम्बन्धो नास्ति अतः ते ब्रह्म न गच्छन्ति मास्तु नाम इन्द्रादिलोकावाप्तिर्भवतु इति चेत् तदपि न भवति कुतः पुण्यकर्म नास्ति पुण्यकर्मरहितत्वेन चन्द्रगमनमपि न सम्भवति एतत्तु समीचीनं तर्हि पञ्चमावाहुता वापः पुरुषवचसो भवन्ति इत्यस्ति खलु पंचम्या बाहुता वावः पुरुषवचसो भवन्ति इति पञ्चमाहुत्याः देहारम्भश्रवणात् देहारम्भः पञ्चमाहुतावेव भवति तस्याः चन्द्रगमनं नास्ति चेत् पुरुषवचसः भवन्ति इति चेत् तदर्थं तु चन्द्रगमनम् अपेक्षितमेव चन्द्रगमनपूर्वकमेव खलु एतेषां कृतेपि देहारम्भः भवेत् अतः देहारम्भाय चन्द्रगमनम् अपेक्षितम् अवश्यं भवति इत्याशङ्क्य आह अवश्यं भवेदेव खलु इति पुनः आशङ्कायां सत्याम् आह न तृतीये फोन आया ना उनको न तृतीये तथोपलब्धेः केवल पापकर्माणः तृतीयं स्थानम् केवल पापकर्माणः तृतीयस्थानं न तृतीये स्थाने देहारम्भाय पञ्चमाहुत्यपेक्षास्ति तृतीये स्थाने ये परं तृतीये स्थाने भवन्ति विद्यायामपि न भवन्ति कर्मणि अपि न भवन्ति नाम एतद्वयमपि परित्यज्य अन्यमार्गे कुकृत्ये भवन्ति दुष्टाः भवन्ति
दोषमेव आचरन्ते विहितं न कुर्वन्ति अविहितं मनाः कुर्वन्ति तेषां कृते देहारम्भाय पञ्चमाहुत्यपेक्षा न अस्ति। कुतः तथा उपलब्धेः तथैव प्रमाणादीनाम् उपलब्धेः प्रमाणस्य उपलब्धिरस्ति तेषां कृते तृतीये ये वर्तन्ते तेषां कृते पापकर्मणां कृते देहारम्भाय पञ्चमाहुत्यपेक्षा नास्ति। नाम पञ्चमाहुत्यपेक्षा विना विद्यमानं यत् देहादिकं तत्तादृशमेव भवति। एतादृश पाञ्चभौतिक कर्माधिकारार्थम् उपासनाधिकारार्थम् अपेक्षितरूपेण विद्यमान शरीरादिकं ते प्राप्तुमेव न शक्नुवन्ति। अतः स्पष्टयति वेत्थ यथा केनासौ लोको न सम्पूर्यते इति द्युलोकस्य अप्राप्ता कः पृच्छन्ति। एते सर्वेपि पापकर्म कुर्वन्ति एवञ्च पुण्यकर्म कुर्वन्ति। पुण्यकर्म कृत्वा ते सर्वेपि तत्र गच्छन्ति। पापकर्मिणः अपि एवमेव अन्ततो गत्वा यमसदनादिकं परिपूर्य तत्र गच्छन्ति। तर्हि स्वर्गादिकं सर्वमपि येभिः जीवैरेव पूर्णं न भवति वा? यद्यपि ब्रह्मलोकः यो वर्तते सः त्रिपाद् विभूतिः, सः अत्यन्तं विस्तृतः लोकः। त्रिपाद् विभूतिः इति विद्यमानत्वात् तत्र अधिकाः भवितुमर्हन्ति। परन्तु एषः लोकः स्वर्गलोकः एकपाद् विभूतौ एव आयाति। एतद् लोकमेव एते सर्वे गच्छन्ति चेत् सः लोकः किं न सम्पूर्यते? पूर्णो न भवति किम्? विश्वे विद्यमानाः सर्वेपि जनाः एकमेव देशम् आगच्छन्ति चेत् किं तद्विश्वं पूर्णं न भवति? नगरे विद्यमानाः सर्वेपि पूर्णरूपेण ग्राममेव प्रविशन्ति तर्हि सः ग्रामः पूर्णो न भवति? भवत्येव खलु? इत्येवं रूपेण यदा प्रश्नं करोति तदानीं पृच्छति तर्हि द्युलोकस्य अप्राप्ता कः? कः एतत् द्युलोकम् अन्तरिक्षलोकं न प्राप्नोति? सर्वे चन्द्रमसं गच्छन्ति चेत् सर्वे आगच्छन्ति चेत् द्युलोकस्य अप्राप्ता कः? भोः एते पापिनः एव द्युलोकस्य अप्राप्तारः। ये परं विहितं न कुर्वन्ति अविहितं कुर्वन्ति तत्तादृशाः इमे पापकर्माणः ते द्युलोकं न प्राप्नुवन्ति। इति द्युलोकस्य अप्राप्ता कः इति प्रश्नस्य प्रतिवचने अथ एतयोः पतोः न कतरेण च तानि इमानि क्षुद्राण्यसकृतावृत्तीनि भूतानि भवन्ति। एतयोः पतोः न कतरेणापि मार्गेण एतयोः पतोः न गच्छति खलु। विद्या मार्गोऽपि नास्ति, कर्ममार्गोऽपि नास्ति, भक्तिमार्गोऽपि नास्ति, कर्ममार्गोऽपि नास्ति। तत्तादृशः अर्चिरादिमार्गमपि न याति, धूम्रादिमार्गमपि न याति। तत्तादृशाः इमे ये वर्तन्ते एते अन्तरिक्षलोकं न प्राप्नुवन्ति। अत्रैव क्षुद्रजीवजन्तुजातादिरूपेण पुनः पुनः आगच्छन्तः भवन्ति। क्षुद्राण्यसकृतावर्तीनि भूतानि भवन्ति। कथं? जायस्वं म्रियस्व इत्येवं रूपेण जनिः नाशः कृमिकीटादिरूपेण भवन्ति। वदामः खलु अत्र एतस्मिन् स्थाने विद्यमान क्षुद्र वस्तूनां संगमेन कृमीणाम् उत्पत्तिः अभवत्।
उत्पन्नाः भवन्ति अत्रैव एते उत्पद्य अत्रैव पुनः किञ्चित् कालं भूत्वा तत्तादृशं क्लेशादिकम् अनुभूय अत्रैव मृताः पुनः उत्पद्यन्ते पुनः नश्यन्ति पुनः उत्पद्यन्ते पुनः नश्यन्ति इत्येवं रूपेण अत्रैव स्वकीय पाप कर्म फल परिपूर्तिपर्यन्तमपि सकृदावृत्तरूपेण अत्रैव भवन्ति। अतः अन्तरिक्षलोकः न सम्पूर्यते। तृतीयं स्थानं तेन असौ लोकः न सम्पूर्यते। ध्यायस्व म्रियस्येत्येतत् तृतीयं स्थानं एतदेव एतेषां पापिनां कृते विद्यमानं तृतीयं स्थानं। तेन कारणेन असौ अन्तरिक्षलोकः इन्द्रादिलोकः न सम्पूर्यते, पूर्णो न भवति। अन्यथा एतेषामेव पापिनां संख्या अधिका, अतः स च लोकः अपि पूर्णः एव भवेत्। यथा इदानीम् अस्माकं लोके एव ग्रामे एव नगरे एव तेषामेव संख्या अधिका, तेन पूर्णा भवति, तथा सोऽपि लोकः पूर्णः एव भवेत्। तेषामेव आधिक्यमिति चेत् तेषामेव राज्यं चलति। पुण्यकर्मणां तु कथमपि तत्र स्थानमेव न भवति। यथा इदानीं कलिकाले अस्मिन् लोके भवति तथा इति तृतीयस्थानस्य द्युलोक अप्राप्तिश्रवणात् द्युलोकस्य प्राप्तिरेव नास्ति, एवमेव श्रूयते, तथा उपलब्धिरस्ति, प्रमाणम् उपलभ्यते। अतः तस्य देहारम्भे तस्य तृतीये यो वर्तते तस्य कृते देहारम्भे किं नापेक्षितं, पञ्चमाहुतेः अपेक्षा नास्ति। पञ्चमाहुत्यन अपेक्षा अस्ति चेत् सः तादृशरूपेण पूर्णरूपेण तत्र गत्वा अनुभूय धूमो भूत्वा अभ्रो भूत्वा वर्षो प्रवर्षति, वर्षो भूत्वा औषधिवनस्पतिरूपेण भूत्वा पुरुषे प्रविश्य पुरुषद्वारा वीर्यादिरूपेण योनिप्रवेशरूपेण तत्र पञ्चम आहुतिरूपेण भूतः पञ्चमाहुतिं प्राप्तः सन् तदनन्तरमेव सः पुण्यकर्म अत्र पुनः आगत्य इतोपि अतिशायित आचरणादिकं कर्तुं स्वकीयपूर्वकर्मानुगुणं देहस्य आरम्भं प्राप्नोति, देहम् अवाप्नोति इत्यर्थः। एवं रूपेण प्राप्तः एषः देहः। अतः तादृशस्य देहस्य पूर्णरूपेण अस्माभिः सदुपयोगः कार्यः इत्येतत् अवगमयितुमेव अयं प्रयासः। तस्य देहारम्भेः पञ्चमाहुत्यनपेक्षत्वं हि उपलभ्यते। पापकर्मिणां पञ्चमाहुत्यपेक्षा नास्ति। स्मर्यतेऽपि च लोके पुण्यकर्मणामपि पुण्यकर्माणः अपि केचन पञ्चमाहुत्या एव देहं प्राप्नुवन्ति इति नास्ति। अतः पञ्चमाहुत्यपेक्षया एव देहारम्भः इति तु न नियमः। द्रौपदी एवञ्च नीलादेवी गोदादेवी एतेषां पञ्चमाहुत्या प्राप्तिः इति नास्ति खलु। एते तद्लोकादिकं गत्वा अनन्तरं वर्षो भूत्वा एवं प्राप्य जनिं प्राप्तवन्तः इति नास्ति। अतः एतेषां कृते पञ्चम्याहुत्यपेक्षा नास्ति इति लोकेपि अवगम्यते। द्रौपद्यादीनां देहारम्भे पञ्चमाहुत्यनपेक्षत्वं शिष्टलोकेपि स्मर्यते। केवलम् अत्र इति न, पापिनां कृते एव देहारम्भो नास्ति, देहारम्भाय पञ्चमाहुत्यपेक्षा नास्ति इति न, पुण्यकर्मणामपि केषाञ्चित् कृते देहारम्भाय एतादृश पञ्चमाहुत्यपेक्षा वर्तते इत्येतत्तु नास्ति। अतः एतेषां कृतेपि देहारम्भाय पञ्चमाहुत्यपेक्षा नास्ति, यतोहि येभिः
पापकर्मणः फलादिकमनुभोक्तव्यम् एवञ्च स्पष्टरूपेण ये के च पुण्यकर्माणः ते सर्वेपि चन्द्रमसं लोकं प्राप्नुवन्ति इत्येव प्रोक्तम् ते सर्वे इति उक्तत्वात् एतेषां कृते तु तत्र प्रसक्तिरेव न भवति श्रुतावपि श्रूयते स्मर्यतेऽपि च इत्युक्तं खलु लोके श्रुतिरपि अस्ति इति दर्शयति केषाञ्चित् देहारम्भे पञ्चमाहुत्यनपेक्षत्वं दृश्यते किमिति तेषां खल्वेषां भूतानां त्रीण्येव बीजानि भवन्ति आण्डजं जीवजम् उद्भिज्जमिति त्रीण्येव बीजानि किमिति आण्डजं जीवजम् उद्भिज्जम् अंडात् जायते इति आण्डजम् अंडजम् जीवात् जायते जीवः इति जीवजः एवञ्च बीजं भूमिम् उद्भिद्य बहिरागच्छति अतः उद्भिज्जम् अंकुरादिना सस्यादिकम् तत्र जीव उद्भिज्यं यद्वर्तते तत्कृते देहारम्भाय पञ्चमाहुत्यपेक्षा अंडाद्यज्जायते तत्कृतेपि पञ्चमाहुत्यपेक्षा अस्ति परन्तु जीवजं यदस्ति जीवाज्जीवस्य उत्पत्तिः तत्र पञ्चमाहुत्यपेक्षा नास्ति एवं स्वेदात् यद् उत्पद्यते कृम्यादिकं तत्रापि पञ्चमाहुत्यपेक्षा नास्ति स्वेदज उद्भिजयोः स्वेदजं जीवाद्यज्जायते तत्रापि अस्ति पञ्चमाहुत्यपेक्षा एवञ्च उद्भिद्य यदायाति सस्यं तत्कृतेपि पञ्चमाहुत्यपेक्षा नास्ति यतोहि पञ्चमाहुत्यपेक्षा कदा योषिति प्रवेशे एव अतः स्वेदजम् एवञ्च उद्भिज्यम् अनयोः द्वयोः पञ्चमाहुत्यपेक्षा नास्ति लोकेऽपि पश्यन्तु तदेव श्रुतिः वक्ति सत्यम् अत्र तु आण्डजम् अण्डजं जीवजम् उद्भिज्यम् इत्युक्तं स्वेदजं तु नोक्तं खलु यद् आण्डजं जीवजम् उद्भिज्यम् इत्यत्र स्वेदजस्य ग्रहणं न दृश्यते इति चेत् वक्ति पुनः तृतीयशब्दावरोधः संशोकजस्य आण्डजं जीवजम् उद्भिज्यम् इत्यत्र तृतीयं किम् उद्भिजम् नाम यत् बीजम् अंकुरम् उद्भिद्य आगच्छति सस्यरूपेण तत्कृते पञ्चमाहुतिः नास्ति नाम योषित्प्रवेशः नास्ति खलु पञ्चमाहुतिः चेत् योषित्प्रवेशः जीवः जायते तत्र तु योषित्प्रवेशो अस्ति अण्डरूपेण जायते तत्रापि योषित्प्रवेशो अस्ति योनिप्रवेशो अस्ति अत्र तु योनिप्रवेशः नास्ति खलु स्वेदज उद्भिजयोः तत्रापि उद्भिज्यं प्रोक्तं स्वेदजं तु तत्र नास्त्येव खलु यत् स्वेदजे उद्भिजेनैव स्वेदजस्यापि ग्रहणं कुतः स्वेदजं संशोकजं शोकाज्जायते इति शोकजं तस्य कृते तत्तादृशः शोकः दुःखं पापम् अतः तस्मात् जायते ततोपि अतिशायितदुःखं स्वेदाज्जायमानस्य कृते कृम्यादीनां कृते अतः संशोकजं तत् इत्यर्थेन संशोकजं जीव उद्भिज्यमपि एवं संशोकजं च इदं स्वेदजमपि अतः उद्भिज्येनैव स्वेदजस्यापि ग्रहणम् स्वेदजस्य अवरोधो नाम संग्रहः केन संशोकजस्य उद्भिज्यशब्देनैव पश्यतु अंडजं जीवजम् इत्येतत् यत् द्वयं वर्तते तत् प्रथमं तु जीवजं जीवात् जीवो जायते
तत्र योनिप्रवेशः अस्ति। पिता मात्रोः सङ्गमेन पुत्रो जायते, एवञ्च अण्डात् जायते। अण्डजनिः अपि योनिप्रवेशादिद्वारा एव भवति। अतः एतद्द्वयमभूत्। तृतीयचतुर्थौ यद्वर्तते तद्द्वयमपि इतोपि हीनतरं जन्म, निहीनं जन्म। किमर्थं भवति? दुःखस्य शोकस्य अधिकत्वात् तत्र तादृशं भवति। अतः ततोपि सम्यक् शोकात् जायमानम् इदम् उद्भिज्जम्। तत्रैव अस्यापि सम्यक् शोकात् जायमानस्य स्वेदजस्यापि अवरोधः संग्रहः। नाम उद्भिज्येनैव संयोगजस्यापि स्वेदजस्यापि संयोगः, अवरोधः, संग्रहः। अतः किं ज्ञायते इति चेत् ये परं पुण्यकर्माणः, ये परं विद्याधिकारिणः, तेषां कृते एव गमनं मिथ्याकारकं वर्तते। एतेषां कृते तु गमनस्य अपेक्षा एव नास्ति। अत्रैव एते वर्तुलरूपेण आवर्तनमेव कुर्वन्तो भवन्ति। अतः केवल पुण्यकर्मणामेव चन्द्रारोहावरोहौ, केवलपापकर्मणाम् अतः केवलपापकर्मणां चन्द्रारोहावरोहौ न सम्भवतः। पुण्यकर्म अस्ति चेदेव चन्द्रारोहावरोहादिकं सम्भवति। पापकर्मिणां कृते तु चन्द्रारोहावरोहोऽपि न भवति इत्यर्थः। अन्यथा पापकर्माणः अपि पुण्यमेव न कुर्युः। यद्यपि अहं यथा कथमपि अहमपि चन्द्रारोहावरोहादिकं करोम्येव, यथा एषः पुण्यकर्मा तथा यज्ञयागाद्यनुष्ठाता तथा, तदानीम् एषः किमर्थं तत्तादृशं कुर्यात्? पूर्णरूपेण अलसः एव भवेत्। न कुर्यादेव एषः, न करोत्येव एषः। अतः स्पष्टेति केवलपापकर्मणां तु चन्द्रारोहावरोहौ सर्वथा न सम्भवतः इति। कृतात्ययेऽनुशयवान् दृष्टस्मृतिभ्यां यथेतमनेवञ्च चरणादिति चेन्न तदुपलक्षणार्थेति कार्ष्णाजनिहीयामित्थक्यमिति चेन्न तदपेक्षत्वात् सुकृतदुष्कृते एवेति तु बादरिः। क्षम्यताम्। अनिष्टाधिकारिणामपि च श्रुतिं स्मरन् संयमनेत्वनुभूयेतरेषामारोहावरोहौ तद्गतिदर्शनात् स्मरन्ति च अपि सप्ता तत्रापि तद्व्यापारादविरोधः विद्याकर्मणोरिति तु प्रकृतत्वात् न तृतीये तथोपलब्धेः स्मर्यतेऽपि च लोके दर्शनाच्च तृतीयशब्दावरोधः संशोकजस्य इति दशसूत्रात्मकम् अनिष्टाधिकारी अधिकरणं सम्पूर्णम्। तदग्रे तत्स्वाभाव्यावत्यधिकरणम्। श्रीमते रामानुजाय नमः।